इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः। अत्र सुव्रतः इति आद्यं नाम शोभनं व्रतम् अस्य अस्ति इति सुव्रतः इति तत्र विग्रहो वक्तव्यः। व्रतशब्दस्य कः अर्थः इति चेत् वारयति विषयभोगात् पुरुषम् इति व्रतम् इति अत्र व्युत्पत्तिः प्रदर्श्यते। वारयति विषयभोगात् पुरुषं विषयभोगात् वारयति नियन्त्रणं करोति इति व्रतम् इति, अथवा व्रत्यते वर्ज्यते सर्वोऽपि भोगः अस्मिन् इति व्रतम् इति द्वेधा अस्माभिः वक्तुं शक्यते। व्रति धातुः अत्र व्रति धातुः भवति घ प्रत्ययः व्रतम् इति शब्दो भवति। शोभनं व्रतं यस्य इति सुव्रतः इति सर्वमपि व्रतं भगवत् स्वरूपमेव इति आरोपं कृत्वा भगवतः स्तुत्यर्थम् इदं नाम प्रयुज्यते सुव्रतः इति। सुव्रताय नमः। तदनन्तरं सुमुखः इति, अत्रापि शोभनं मुखं यस्य सः सुमुखः इत्येव पूर्ववत् विग्रहः वक्तव्यः। शोभनं रमणीयं सुन्दरं मुखं यस्य सः सुमुखः। लोकप्रसिद्ध एव अर्थः सुमुखाय नमः इति स्तुत्यर्थं प्रयोक्तव्यं। तदनन्तरं सूक्ष्मः इति। सूक्ष्मः इति शब्दः स्थूलशब्दस्य विपरीतशब्दः। तत्र सूचपैशून्ये इति धातुः, सूचपैशून्ये इति धातुः, तस्मात् धातोः क्स्मन् प्रत्ययः, तस्मिन् कृते सूक्ष्मः इति षत्वञ्च जायते, तदानीं सूक्ष्मः इति शब्दो लभ्यते। अत्यन्तं सूक्ष्मः इति अत्यन्तम् अल्पपरिमाणे वस्तुनि लोके प्रयुज्यते, अथवा सुलभतया यद् अवगन्तुं न शक्यते यस्य स्वरूपं तदपि सूक्ष्मम् इति लोके उच्यते। तत्र द्वितीयः यः अर्थः इदानीम् उक्तः स एव अत्र ग्राह्यो भवति। भगवतः स्वरूपं वास्तविकं स्वरूपं सुखेन अवगन्तुं न शक्यं, यत्नेनैव अवगन्तव्यम् इति कृत्वा तत् सूक्ष्मम् इत्युच्यते। अतः भगवान् सूक्ष्मः इति शब्देन स्तूयते। सूक्ष्माय नमः। तदनन्तरं सुघोषः इति। शोभनः घोषः यस्य सः सुघोषः, पूर्ववदेव विग्रहः। घोषशब्देन शब्दविशेषः उच्यते। प्रकृते च वेदरूपः शब्दः ग्राह्यः, यस्य भगवतः विषये सर्वोऽपि वेदः प्रवर्तमानः अस्ति इति कृत्वा वेदघोषः, शोभनो घोषः, श्रेयस्करः अयं घोषः शब्दघोषः, सः यस्य विषये वर्तते, भगवद्विषये वर्तते, भगवत् स्तुत्यर्थं वैदिकैः प्रयुज्यते इति कृत्वा शोभनो घोषः वेदघोषः यस्य यं विषयीकृत्य अस्ति सः भगवान् सुघोषः इत्यनेन नाम्ना स्तूयते इति। घोषशब्दस्तु घुषिर् अविशब्दने इति धातोः निष्पन्नः। घञ् प्रत्यये कृते निष्पद्यमानः शब्दः घोषः इति शब्दः। सुघोषाय नमः इति चतुर्थ्यां प्रयोक्तव्यम्। तदनन्तरं सुखदः इति। सुखं ददाति इति सुखदः, अथवा सुखं द्यति इति सुखदः इत्युक्ते दान्यधातुः अथवा द्य धातुः द्यति इत्यत्र नाशयति इत्यर्थः, दान्य धातोः ददाति इत्यर्थः, प्रयच्छति इत्यर्थः। एवञ्च सुखम् अन्येभ्यः प्रयच्छति इति वा सुखं नाशयति इति वा अर्थद्वये अयं शब्दः सुखदः इति शब्दः प्रयोक्तुं शक्यते। अर्थस्तु औचित्यानुसारम् अस्माभिः वक्तव्यः। पुण्यवतां सुखं ददाति, पापवतां दुःखं ददाति इत्येवं सुखं नाशयति इत्येवं सुखदः इति अर्थद्वये अस्य शब्दस्य प्रयोगः सम्भवति। सुखं ददाति इत्यर्थे एव प्रसिद्धप्रयोगः लोके वर्तते। सु उपसर्गपूर्वकात् अत्र खन धातोः डप् प्रत्ययः, तदा सुखम् इति शब्दस्य निष्पत्तिः। अनन्तरं पूर्वोक्तरीत्या विग्रहो वक्तव्यः। तदानीं सुखदः इति शब्दो लभ्यते। सुखदाय नमः इति चतुर्थ्यां प्रयोक्तव्यम्। तदनन्तरं सुहृत् इति शब्दः। हृत् शब्दः हृदयम् इत्यर्थे
लोके प्रसिद्धः प्रयुज्यते। हृञ् धातोः कयन् प्रत्ययः, तस्मिन् प्रत्यये कृते हृदयम् इति शब्दः। ह्रियते विषयैः इति हृदयम् इति अत्र व्युत्पत्तिः व्याख्याने प्रदर्श्यते। विषयैः विषयाणां सम्बन्धेन यत् ह्रियते तत्र आकर्षणं प्राप्य तेन वशीकृतं भवति विषयेण, इदं वशीकृतं भवति इत्यभिप्रायेण हृदयम् इति शब्दः निष्पादितः अस्ति। तस्यैव हृदयशब्दस्य हृदादेशः क्रियते, तदानीं हृदयम् इत्यस्मिन्नेव अर्थे हृत् शब्दः लभ्यते। एवञ्च सुष्ठु हृदयं यस्य सः सुहृत् इति सुहृत् शब्दस्य विग्रहस्तु हृदयशब्दमादाय वक्तव्यः। सुष्ठु हृदयं यस्य सः सुहृत् इति, सुहृदे नमः इति चतुर्थ्यां प्रयोगो भवति। सुखदः सुहृत् अनन्तरं मनोहरः इति अग्रिमं नाम। मनधातोः असुन् प्रत्यये मनः शब्दः जायते। मनः मनसि मनांसि इति सकारान्तशब्दः। मनः हरति इति मनोहरः इति तत्र विग्रहः। हृञ् हरणे इति धातोः अच् प्रत्यये हरः इति शब्दो भवति। मनोहरति इति मनोहरः। सर्वस्यापि प्राणिनः मनः अयं स्वसमीपम् आनयति इत्येवं भगवतः मनोहरत्वं प्रसिद्धम्। अथवा तत्त्वज्ञानं प्रदाय मनो नाशयति, ये मुमुक्षवः भवन्ति, मोक्षयोग्याः भवन्ति, तेषां कृते तत्त्वज्ञानं प्रदाय मनो नाशयति इति वा अर्थं स्वीकृत्य भगवान् मनोहरः इति नाम्ना स्तूयते। मनोहराय नमः इति चतुर्थ्यां प्रयोगः कर्तव्यः। ततः परं जितक्रोधः इति, जि जये इति धातोः कृतिन् प्रत्यये जितः इति शब्दो भवति। क्रुधः क्रोधे इति कश्चन धातुः, तस्मात् घञ् प्रत्यये क्रोधः इति अपरः शब्दः। एतत् शब्दद्वयं निष्पाद्य अनन्तरं जितः क्रोधो येन सह जितक्रोधः इति बहुव्रीहिः कर्तव्यः। जितक्रोधः इति समस्तपदं लभ्यते। येन क्रोधः जितः, क्रोधस्य उपरि जयः प्राप्तः, येन क्रोधशून्यः इत्यर्थो भवति। अनेन नाम्ना भगवान् स्तूयते। जितक्रोधाय नमः इति। तदनन्तरं वीरबाहुः इति, वीरो बाहुः अस्य इति वीरबाहुः इत्येव विग्रहः। वीरशब्दस्य विक्रमसहितः, विक्रमवान् इत्यर्थः। वीरः इत्युक्ते वीर्यवान्, विक्रमशाली इति अर्थो भवति। वीरधातुः इत्येव धातोः वीरधातुः, तस्मात् अच् प्रत्यये वीरः इति शब्दो जायते। वीर बाहुशब्दस्य हस्तः इति अर्थस्तु लोके प्रसिद्धः। एवञ्च यस्य भगवतः हस्तः लोकपरिरक्षणार्थम् अपेक्षितं वीर्यं वहति, सः भगवान् अनेन शब्देन स्तूयते वीरबाहुः इति। सर्वोऽपि भगवतः उद्यमः लोकरक्षणार्थं भवति इति अभिप्रायेण भगवत्स्तुत्यर्थं वीरबाहुः इति शब्दस्य प्रयोगः कृतः। उकारान्तशब्दः वीरबाहवे नमः इति चतुर्थ्यां प्रयोगः सिद्ध्यति। अन्तिमं नाम विदारणः इति। दृविदारणे इति धातुः। विदारणं नाम नाशनम् इत्यर्थः। वि उपसर्गः, विशेषेण दारयति, नाशयति, दुष्टान् नाशयति इति भगवतः पराक्रमः दुष्टनाशनार्थम् अवतारादिग्रहणेन भगवतः उद्यमः पुराणेषु प्रसिद्धः। दृविदारणे इति धातोः कर्तरि लुट् प्रत्ययः। विदारयति इति विदारणः। विदारयति अधार्मिकान्, दुष्टान् विदारयति, विनाशयति इत्यभिप्रायेण इदं नाम भगवतः स्तुत्यर्थं प्रयुज्यते। विदारणाय नमः।